नमस्ते प्रिय प्रेक्षक अत्र श्री कल्याणवर्मण विरचितात् सारावली नाम ग्रन्थात् समुद्धृतः श्लोकः 18 अध्यायात् समुद्धृतः श्लोकः अहमत्र पठामि। अत्र पञ्चग्रहयोगनिरूपणमेव अत्र आचार्यः करोति। योगेऽस्मिन् जातः नरः कीदृशः भवति इति आचार्यः अत्र स्पष्टतया विशदीकरोति च। योगोऽयं सुयोगः न भवति। अस्मिन् योगे समीचीनत्वं न विद्यते। असमीचीनरीत्या एव आचार्यः अत्र विशदीकरणम् अत्र आचार्यः श्लोकस्य विशदीकरणं करोति। भवन्तः श्लोकं पठन्तु। दीर्घो रोमशगात्रो मरणोत्साही सुखार्थसुखहीनः स्यात् पञ्चभिरेकस्थैः इनचन्द्रबुधार्कि भृगुपुत्रैः। अतः श्लोकस्य सारांशः योगेऽस्मिन् जातः नरः दीर्घः भवति। सः दीर्घशरीरः भवति इत्यर्थः। दैर्घ्ययुक्तः भवति, दीर्घशरीरः भवति सः। पुनः सः रोमशगात्रः भवति अथवा लोमशगात्रः भवति, सुरोमगात्रः भवति। अस्य शरीरः कजसमूहयुक्तः भवति। पुनः सः मरणोत्साही भवति। मरणे अस्य उत्साहः अस्ति इत्यर्थः। अस्य मृत्युचिन्ता वर्तते। सः आत्महत्याविषये सः आसक्तः भवति इत्यर्थः। पुनः सः सुख अर्थ सुधहीनः भवति। सः सुखेन अर्थेन सुधेन च हीनः परित्यक्तः भवति इत्यर्थः। अतः एव अस्य मनसि मरणचिन्ता जायते। अत्र एषः योगः समीचीनयोगः न भवति। योगेऽस्मिन् असमीचीनत्वं सर्वत्र द्रष्टुं शक्यते। धन्यवादः।